नमः। कल्याणमन्दिरमुदारमवद्यभेदी भीताभय प्रदमनिन्दितमङ्घ्रिपद्मम् संसारसागरनिमज्जदशेषजन्तु पूतायमानमभिनम्य जिनेश्वरस्य यस्य स्वयं सुरगुरुर्गरिमाम्बुराशिः स्तोत्रं सुविस्तृतमतीर्न विभुर्विधातुम् तीर्थेश्वरस्य कमठस्मयधूमकेतोस्तस्याहमेष किल संस्तवनं करिष्ये। सामान्यतोऽपि तव वर्णयितुं स्वरूपमस्मादृशः कथमधीश भवन्त्यधीशः। दृष्टोऽपि कौशिकशिशुर्यदि वादिवाधो रूपं प्ररूपयति किं किल घर्मरश्मिः। मोहक्षयादनुभवन्नपि नाथमर्त्यो नूनं गुणान् गणयितुं न तव क्षमेत। कल्पान्तवान्तपयसः प्रकटोऽपि यस्मान् मीयेत केन जलधेर्ननुरत्नराशिः। अभ्युद्यतोऽस्मि तव नाथ जडाशयोऽपि कर्तुं स्तवं लसदसङ्ख्यगुणाकरस्य। बालोऽपि किं न निजबाहुयुगं वितत्य विस्तीर्णतां कथयति स्वधियाम्बुराशिः। ये योगिनामपि न यान्ति गुणास्तवेश वक्तुं कथं भवति तेषु ममावकाशः। जाता तदेवमसमीक्षितकारितेयं जल्पन्ति वा निजगिरा ननु पक्षिणोऽपि। आस्तामचिन्त्य महिमाजिनसंस्तवस्ते नामापि पाति भवतो जगन्ति। तीव्रातपोपहतपान्थजनान्निदाघे प्रीणाति पद्मसरसः सरसोऽनिलोऽपि। हृद्वर्तिनि त्वयि विभो शिथिलीभवन्ति जन्तोः क्षणेन निबिडा अपि कर्मबन्धः। सद्यो भुजङ्गममया इव मध्यभागमभ्यागते वनशिखण्डिनि चन्दनस्य। मुच्यन्त एव मनुजाः सहसा जिनेन्द्र रौद्रैरुपद्रवशतैस्त्वयि वीक्षितेऽपि। गोस्वामिनि स्फुरिततेजसि दृष्टमात्रे चौरैरिवाशु पशवः प्रपलायमानैः। त्वं तारकोचिन कथं भविनां त एव त्वामुद्वहन्ति हृदयेन यदुत्तरन्तः। यद्वा धृतिस्तरति यज्जलमेष नूना मन्तैर्गतस्य मरुतः स किलानुभावः। यस्मिन् हरप्रभृतयोऽपि हतप्रभावः सोऽपि त्वया रतिपतिः क्षपितः क्षणेन।
विद्यापिताहुतभुजः पयसाथयेन पीतं न किं तदपि दुर्धरवाडवेन स्वामिन्ननल्पगरिमाणमपि प्रपन्नम् त्वां चन्तवः कथमहो हृदये दधानः जन्मोदधिं लघुतरन्त्यतिलाघवेन चिन्त्यो न हन्तमहतां यदि वा प्रभावः क्रोधस्त्वया यदि विभो प्रथमं निरस्तो ध्वस्तास्तदा बत कथं किल कर्मचौरः क्लोशत्यमुत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि त्वां योगिनो जिन सदा परमात्मरूप मन्वेषयन्ति हृदयाम्बुजकोशदेशे पूतस्य निर्मलरुचेर्यदि वा किमन्य तक्षस्य सम्भवि पदं ननु कर्णिकायः ध्यानाज्जिनेश भवतो भविनः क्षणेन देहं विहाय परमात्मदशां व्रजन्ति तीव्रानलादुपलभावमपास्य लोके चामीकरत्वमचिरादिवधातु भेदः अन्तः सदैव जिनयस्य विभाव्यसे त्वं भव्ये हि कथं तदपि नाशयसे शरीरम् एतत् स्वरूपमथ मध्यविवर्तिनो हि यद्विग्रहं प्रशमयन्ति महानुभावः आत्मा मनीषिभिरयं त्वदभेदबुद्ध्या ध्यातो जिनेन्द्र भवतीह भवत्प्रभावः पानीयमप्यमृतमित्यनुचिन्त्यमानं किं नामनो विषविकारमपाकरोति त्वामेव वीततमसं परवादिनोऽपि नूनं विभो हरिहरादिधिया प्रपन्नः किं काचकामलिभिरीशसितोऽपि शङ्खो नो गृह्यते विविधवर्णविपर्ययेण धर्मोपदेशसमये सविधानुभावा दास्तां जनो भवति ते तरुरप्यशोकः अभ्युद्गते दिनपतौ समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोकः चित्रं विभो कथमवाङ्मुखवृन्तमेव विश्वक्पतत्यविरलासुरपुष्पवृष्टिः त्वद्गोचरे सुमनसां यदि वा मुनीश गच्छन्ति नूनमध एव हि बन्धनानि स्थाने गभीरहृदयो दधि सम्भवायः पीयूषतां तव गिरः समुदीरयन्ति पीत्वा यतः परमसम्मदसङ्गभाजो भव्या व्रजन्ति तरसाप्यजरात्मरत्वम् स्वामिन् सुदूरमवनम्य समुत्थितम्
पतन्तो मन्ये वदन्ति शुचयः सुरचामरौघः येऽस्मै नतिं विदधते मुनिपुङ्गवाय ते नूनमूर्ध्वगतयः खलु शुद्धभावः श्यामं गभीरगिरमुज्ज्वलहेमरत्न सिंहासनस्थमिह भव्यशिखण्डिनस्त्वाम् आलोकयन्तिरभसेन नदन्तमुच्चैश्चामेकरात्रिशिरसि वनवाम्बुवाहम् उद्गच्छता तवसि तद्युतिमण्डलेन लुप्तच्छदच्छ विरशोकतरुर्बभूव सान्निध्यतोऽपि यदि वा तव वीतराग निरागतां व्रजति को न सचेतनोऽपि भो भो प्रमादमवधूय भजध्वमेन मागत्य निर्वृतिपुरीं प्रति सार्धवाहम् एतन्निवेदयति देवजगत्त्रयाय मन्येन दन्नभिनभः सुरदुन्दुभिस्ते उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विधुरयं विहताधिकारः मुक्ताकलापकलितोल्लसितातपत्र व्याचात्रिधा धृततनुर्ध्रुवमभ्युपेतः स्वेन प्रपूरितजगत्त्रयपिण्डितेन कान्तिप्रतापयशसामिव सञ्चयेन माणिक्यहेमरजतप्रविनिर्मितेन सालत्रयेण भगवन्नभितो विभासि दिव्यस्त्रजोजिननमत्रिदशाधिपानां मुत्सृज्य रत्नरचितानपि मौलिबन्धान् पादौशयन्ति भवतो यदि वा परत्र त्वत्सङ्गमे सुमनसो न रमन्त एव त्वं नाथ जन्मजलधेर्विपराङ्मुखोऽपि यत्तारयस्य सुमतो निजपृष्ठलग्नान् युक्तं हि पार्थिवनिपस्य सतस्तवैव चित्रं विभो यदसि कर्मविपाकशून्यः विश्वेश्वरोऽपि जनपालकदुर्गतस्त्वं किं वाक्षरप्रकृतिरप्यलिपिस्त्वमीश अज्ञानवद्यपि सदैव कथं चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतु प्राग्भारसंभृतनभांसि रजांसि रोषा तुत्थापितानि कमठेन शठेन यानि छायापितैस्तव ननाथ हताशो ग्रस्तस्त्वमीभिरयमेव परं दुरात्मा यद्गर्जदूर्जितघनौघमदभ्रभीमं भ्रश्यत्तडिन्मुसलमांसलघोरधारम् दैत्येन मुक्तमथ दुस्तरवारिदध्रे तेनैव तस्य जिनदुस्तरवारिकृत्यम् ध्वस्तोर्ध्वकेशविकृताकृतिमर्त्यमुण्ड
प्रालम्बभृद्भयदवक्त्रविनेयदग्निः प्रेतव्रजः प्रतिभवन्तमपीरितो यः सोऽस्याभवत् प्रतिभवं भवदुःखहेतुः। धन्यास्त एव भुवनाधिपये त्रिसन्ध्या माराधयन्ति विधिवत् विधुतान्यकृत्याः। भक्त्योल्लसत्पुलकपक्ष्मलदेहदेशः पादद्वयं तव विभो भुवि जन्मभाजः। अस्मिन्नपार भववारिनिधौ मुनीश मन्येन मे श्रवणगोचरतां गतोऽसि। आकर्णिते तु तव गोत्रपवित्रमन्त्रे किं वा विपद्विषधरी सविधं समेति। जन्मान्तरेऽपि तव पादयुगं न देव मन्ये मया महितमीहितदानदक्षम्। तेनेह जन्मनि मुनीश पराभवानां जातो निकेतनमहं मथिताशयानाम्। नूनं न मोहतिमिरावृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽसि। मर्माविधो विधुरयन्ति मामनर्थः प्रोद्यत्प्रबन्धगतयः कथमन्यथैते। आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या। जातोऽस्मि तेन जनबान्धव दुःखपात्रम् यस्मात् क्रियः प्रतिफलन्ति न भावशून्यः। त्वं नाथ दुःखि जनवत्सल हे शरण्य कारुण्यपुण्यवसते वशिनां वरेण्य। भक्त्यानते मयि महेश दयां विधाय दुःखाङ्कुरोद्दलन तत्परतां विधेहि। निस्सङ्ख्यसार शरणं शरणं शरण्य मासाद्य सादितरिपु प्रथितावदातम्। त्वत्पादपङ्कजमपि प्रणिधानवन्ध्यो वध्योऽस्मि चेत् भुवनपावनहाहतोऽस्मि। देवेन्द्रवन्द्यविदिताखिलवस्तुसार संसारतारकविभो भुवनाधिनाथ। त्रायस्वदेव करुणाहृदमापुनेः सीदन्तमद्य भयद व्यसनाम्बुराशिः। यद्यस्ति नाथ भवदन्हि सरोरुहाणां भक्तेः फलं किमपि सन्ततसञ्चितायः। तन्मे त्वदेकशरणस्य शरण्यभूयः। स्वामी त्वमेव भुवनेत्र भवान्तरेऽपि। इत्थं समाहितधियो विधिवज्जिनेन्द्र सान्द्रोल्लसत्पुलककञ्चुकिताङ्गभागः। त्वद्बिम्बनिर्मलमुखाम्बुजबद्धलक्ष्या ये संस्तवं तव विभो रचयन्ति भव्यः।
जननयन कुमुदचन्द्र प्रभास्वराः स्वर्गसम्पदो भुक्त्वा ते विगलित मलनिचया अचिरान्मोक्षं प्रपद्यन्ते अचिरान्मोक्षं प्रपद्यन्ते।